नारायणे नमोस्तुते लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः शचिपुन्द्राभ्यां नमः अरुन्धती वसिष्ठकाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः अयं मुहूर्तस्य मुहूर्तोऽस्तु भारद्वाजगोत्रोद्भवस्याः हरीशनामधेयस्यां धर्मपत्नी वंशितादेवनामधेयस्यां सुपुत्रस्याः सुपुत्रस्याः अथर्वनामधेयस्यां पुत्रगणेशनामधेयस्यां सकुटुम्बस्य सपरिवारस्य द्रवन्ते राजा वरुणो द्रवन्द्रेवो बृहस्पतिः द्रवन्द्र इन्द्रश्चाग्निश्च राट्टन्धालयतां ध्रुवं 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 स्थिरं स्थिरं सुमुहूर्तकालेनां सूर्यादीनां नवानां ग्रहाणाम् अत्यंत अनुकूलता फलसिद्धिरस्तु श्रीरामचंद्रः आश्रित पारिजातः समस्त कल्याण गुणाभिराम सीता मुकाम्बोरुह शंकरीतः निरंतरं मंगलमातये रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रविकुलान्वयं रत्नदीपम् अजानुबाहुम् अरविन्ददलायदाक्षं रामं निशाचरविनाशकरं नमामि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः द्रवन्ते राजा वरुणो द्रवन्द्रेवो बृहस्पतिः द्रवन्द्र इन्द्रश्चाग्निश्च राट्टन्धालयतां ध्रुवं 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 स्थिरं स्थिरं सुमुहूर्तकालेनां सूर्यादीनां नवानां ग्रहाणाम् अत्यंत अनुकूलता फलसिद्धिरस्तु चिरंजीव चिरंजीव सुखी भव अग्निर्वसतिर्भव आदित्यायुव तेजो भव विष्णुर्व श्रीमान् भव ब्रह्मायुर्भव आयुरायुर्भव इमे श्रिये पद्महस्ते सुगन्धे वक्षस्थलैः पुण्यसुजायमानैः प्रमोदमानैः रभिमन्यमानैः पुत्रैः पौत्रैः सुहृतां दीर्घमायुः अश्वदायी च गोदायी धनदायी महाजने धनं मे सुतां देवीं सर्वकार्यात् प्रसिद्धयेत् पुत्रपौत्रधनं धान्यम् अत्यत्वाया विघोरवं प्रजानां भवति मासाम् आयुष्वन्तं करोतु मां चन्द्राभां लक्ष्मीं ईशानां सूर्याभां